द्वितीयस्कन्धः अथैकत्रिंशोऽध्यायः 31st chapter from sloka 23. Kapila uvacha एवं कृतमतिर्गर्भे दशमास्यस्तु वन् ऋषिः सद्यक्षिपत्यवाचीनम् प्रसूत्ये सूतिमारुतः तेनावसृष्टः सहसा क्षीर आतुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हतः स्मृतिः पतितो भुव्यसृत्रे इष्टा भूरिव चेष्टते रोरूयति गते ज्ञाने विपरीतां गतिं गतः परच्छन्दं न विदुषा पुष्यमानो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितोषुषि पर्यङ्के जन्तुस्वेद जदूषिते एषः कण्डूयनेन्द्राणाम् असनोत्थानचेष्टने सुदन्त्यामत्वचन्दंशा वशकामत्पुनादयः रुदन्तं विगतज्ञानम् शिव
प्रमयक्रिमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौकण्डमेव च अलब्धाभीप्सितो ज्ञानात् युद्धमन्यस्तु चार्पितः सह देहेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय च आत्मनः पंचभिरारब्धे देह्य बुधो सकृत् अहं ममेत्य सद्ग्राहः करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो याति संस्कृतिम् यो नु याति तदक्लेशम् अविद्या कर्मबन्धनः यदि असद्विपति पुनः कृष्णोदर कृतोद्यमैः आस्थितः रमते जन्तुः तमो विशति पूर्ववत् सत्यं शौचं दया मौनम् बुद्धिश्रीर्यशक्षमा शमोदमो भगच्छेति यत्सङ्गात् याति संशयम्
साधुषु संगं न कुर्यात् शोच्येषु योषित् क्रीडा मृगेषु च न तथास्य भवेन् मोहः बन्धश्चान्यः प्रसङ्गतः योषित् सङ्गाद् यथा पुंसः यथा तत्सङ्गि सङ्गतः प्रजापति स्वादुहितरम् स्वादद्रूपदर्शितः रोहिद्भूतां सोन्वदावत् वृक्षरूपी हतत्रपः सृष्टेषु सोन्वखण्डितधीः पुमान् कृशं नारायणमृते योषिन्मय्येह मायया अलम मे पश्य माया श्रीमय्यादयिनो दिशा या करोति पदाक्रान्तान् विजृम्भेन केवलम् संगं न कुर्यात् प्रमदातु जातु योगस्य पारं परमारुरुक्षोः मत्सेवया प्रतिलब्धफलाभः वदन्ति यानि निरयद्वारमस्य योपयाति शनैर्माया योषिद्धेव विनिर्मिता तान्
समीक्षेतात्मनो मृत्युम् तृणैः कूपमिवावृतम् या मन्यते पतिन्मोहात् मन्माया वृषभायति त्वं स्त्रीसङ्गतः प्राप्तः वित्तापत्यगृहप्रदम् कामात्मनो विजानीयात् पत्यपत्यगृहात्मकम् दैवोपसादितं मृत्युम् मृगयोर्गायनं यथा देहेन जीवभूतेन लोकालोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान् जीवो हि अस्यानुगादेहः भूतेन्द्रियमनोमयः तन्निरोधोऽस्य मरणम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येच्छा योग्यता यदा तत्पञ्चत्वम् अहम्मानात् उत्पत्तिर्द्रव्यदर्शनम् यथाक्ष्णो द्रव्यावयव दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टुः द्रष्टुत्वायोग्यतानयोः तस्मान्न कार्यः सन्त्रासः
न कार्पण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरः मुक्तसङ्गश्चरेदिह सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया माया विरचिते लोके शरेण्यस्य कलेवरम्